ॐ श्री दुर्गायै नमः। प्रथमोऽध्यायः विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्नेस्तत्त्वं, ऋग्वेदः स्वरूपं। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघान्, शूलाम्बुशोण्डीं शिरः, शङ्खं सन्धदतीं करैस्त्रिनयनां, सर्वाङ्गभूषावृतां, नीलास्मद्दुतिमास्य पाददशकां, सेवे महाकालिकां। यामस्तौस्वपिते हरौ कमलजो, हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै, ॐ नमश्चण्डिकायै, ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेया उवाच। सावर्णि सूर्यतनयो यो मनुः कथयतिष्ठमः, निशामयतदुत्पत्तिं विस्तराद्गदतो मम, महामायानुभावेन यथा मन्वन्तरादिपः, शबभूव महाभागः सावर्णिस्तनयो रवेः, स्वारोचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः, सुरतो नाम राजा भूत्समस्ते चितिमण्डले। तस्य पालयतः सम्यक् प्रजः पौत्राणि बहुरसान्, बभूभुशत्रवो भूपाः कोलाविध्वंसिनस्तदा, तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः, न्यूनैरपि शतैर्युद्धे कोलाविध्वंसिभिर्जितः। ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः, अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृतं तत्रापि स्वपुरे ततः। ततो मृगयाभ्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गहनं वनं, स तत्राश्रममद्राक्षीध्वजवर्यस्य मेधसः, प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितम्। ततस्तौ कञ्चित् सकालं च मुनिना तेन सत्कृतः, इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे, सोचिन्तयत् तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृतैस्तैरसद्धृतैर्धर्मतः पाल्यते न वा, न जाने स प्रधानो मे शूरहस्ति सदा मदः, मम वैरिवसंयातः कान् भोगानुपलप्स्यते, एममानुगता नित्यं
प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीव्रताम् असम्यग्व्यवशीलैस्तैः कुर्वद्भिः सततं वयं संचितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्षसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोधितं प्रत्युवाच सतं वैश्यः प्रशयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रधारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्धारैः पुत्रैराधाय मे धनं वनमव्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्व्रता दुर्व्रतः किं नु मे सुताः राजोवाच ऐर्निरस्तो भवान् लब्धैः पुत्रधारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद् यथा प्राह भवानस्मत्कृतं वचः एवमेतद् यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यहि सन्तज्य पितृस्नेहं धनलोभैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्नमनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा कश्चिच्चक्रतुर्वस्य पार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्वत दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराजस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्व्रतैस्तथोज्जितः
स्वजनेन च सन्त्यक्तस्ते सुहार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ द्रष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकानन्दस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य चन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्दः प्राणिनः केचिद्धातावन्दास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यद्रष्टयः ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यतथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र सा विलासा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं नु पश्यसि तथापि मम तावत्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतिः महामाया हरश्चैषा तया सम्मोहिते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृत्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् प्रवीति कथमुत्पन्ना सा कर्मस्याश्च किं दुज यत्प्रभावा च सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ते कार्णवीकृते आस्तिर्यशेषमवजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ
विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माण्डमुद्यतौ सनाविकमले विष्णुस्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधां त्वं हि वषट्कारः स्वरात्मिका स्वधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतदार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमध्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहतिरूपान्ते जगतोऽस्य जगन्मये महावेद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महाश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभावनी कालरात्र महारात्र मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गनी शूलनी घोरा गदनी चक्रणी तथा शङ्खनी चापनी बाणा भुसुण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यस्तुति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सदा सत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमीश्वरः विष्णुः शरीरग्रहणामहमीशान एव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमेतं प्रभावैश्वरी रुदारैर्देवी संस्तुता मोहयेतौ दुरादर्शा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णुः प्रबोधनार्थाय निहन्तं मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथो रसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः
उत्तस्तौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सदद्रसे च तौ मधुकैटभो दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्त्वं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्या भुवावपि किमन्येन वरेणात्र एतावद्धिव्रतं मम ऋषुरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहि नयत्योर्वी सलिलेन परिप्लुता ऋषुरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। श्रीजगदम्बायै चरणकमलेभ्यो अर्पणमस्तु।